అమరసింహన అమర కోశద ఎరడన వర్గపురవర్గ అదన వాచన హీగే పూ స్త్రీ పురి స్త్రీపురీనగర్యౌత్తం పుటభేదనం స్థానీయం నిగమోన్యత్తు నగరాత్పురం తచ్చాకా నగరం వేషో వేష్యాజనసమాశ్రయ स्यात् साके तमयोध्यायां विदेहो मिथिलापुरी काशी काशीवाराणसा वाराणसवंशीविशालाच्चोज्जयिनीन्यपि महोदया कन्यकुब्जा कन्याकुब्जं महोदयं प्राग्ज्योतिषं कामरूपं द्वारकाद्वार द्वारवत्यपि आपणस्तु निषद्यायां विपणिः पण्यवीथिका रथ्य प्रतोढिर्विशिख स्याच्चयोन्वप्रमस्त्रिया प्राकारो वरुणः सारः प्राचीनं प्रान्ततो वृष्णी भित्तिस्त्रीकुड्यमेडूकं यदन्तर्न्यस्तकीकसं गृहगेहोदवसितं वेश्मसद्मनिकेतनं निशान्तवस्वसदनभुवनागारमन्दिरम् गृहा पुंसि च भूम्यैव निलयालयाः धिष्णमोको निवसनं स्थानावसथवास्तु च संस्थायमुटजं धाम निवेशशरणं क्षयः कूटो द्वयो शालः सभासं जवनं त्विदं चतुःशालं मुनीनां तोपर्णशालोटजोऽस्त्रियां चैत्यमायतनं तुल्यै वाजिशाला तु मन्दुर आवेशनं शिल्पिशाना, प्रवा प्रपा पानीयशालिक मठश्छत्रादिनिलयो गञ्जा तु गर्भागारं वासगृहम् अरिष्ठं सूतिकागृहं कुट्टिमोऽस्त्रीनिबद्धा भूश्चन्द्रशालाश्रोगृहं वातायनं गवाक्षस्यान्मण्डपोऽस्त्रीजनाश्रयः हर्म्यादिर्धनिनां वासः प्रासादो देवभूभुजां सौधोऽस्त्रीराजसदनमुपकार्योपकारिक स्वस्तिकः सर्वतो भद्रो नन्द्यावर्ता दयोऽपि च पिच्छन्दकः प्रभेदा हि भवन्तिश्वरसद्मनं स्त्र्यगारभूभुजाम् अन्तःपुरं स्यादवरोधनं शुद्धान्तश्चावरोधश्च स्यादत्तक्षौममस्त्रियां प्रपा प्रघाण प्रघणालिन्द बहिर्द्वारः प्रकोष्टके गृहावग्रहणी देहल्यङ्गुणं चत्वराजरे अधस्ताद्दारुणिशिला नासादारूपरिस्थितं प्रच्छन्दमं तद्वारं स्यात्पक्षद्वारं तु पक्षकः वलिकनीव्रेपटलभ्रान्तेऽथ पटलं छदिः गोपानसीतोलभीच्छादने वक्रदारुणी कपोतपालिकायां तु विटङ्कं पुन्नपुंसकं स्त्री द्वाद्वारं प्रतीहारः स्याद्वितर्दिस्तु वेदिक स्त्री बहिर्द्वारं पुरद्वारं तु गोपुरं कूटं पूर्द्वारि युद्धस्मिन्नखस्तस्मिन्नच्छत्रिषु कवाडम् अररं तद्विष्कं भोर्गलं मन आरोहणं स्यात् सोपानं निःश्रेणिस्त्वधिरोहिणी सम्मार्जनी शोधनी स्यात् सङ्करोऽवकरस्त क्षिप्ते मुखं निःसरणं सन्निवेशो निकर्षणं समौ संवस तग्रामौ वेश्म भूर्वास्तुरस्त्रियाम् ग्राम तमुपशल्यं सियात् स्त्री मे मुभे घोष आभीपल सियात्कण इति पुरवर्गः